शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वाजो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवद तद्वक्तारमवद अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ अध पुरुषो हवै नारायणो कामजत प्रजासृजेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खम्बाज्योतिरावः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रणीयन्ते एतद्ऋग्वेदशिरोजाधीते ॐ अध नित्यो निष्कलङ्को निर्ख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतद्यजुर्वेदशिरोजाधीते यमुक्त्वा मुच्यते योगी जन्मसंसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति कथितं परं पुण्डरीकं विज्ञानघनं तस्मात्तदिताभमात्रं गोविन्द ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेको नारायणो कारणरूपमकारोधीते प्रातरधे जानो रात्रिकृतं पापो न ठजते सारमधे जानो दिवस कृतं पापो न ठजते सारं प्रातरधे जान पापो पापो भवति माद्यन्दिनमादित्याभिमुखो धीजानः पञ्चपादकोपपादकात् प्रमुच्यते सर्ववेदपारायणपुण्यं लभते नारायणधारज्यमवाप्नोति नारायणधारज्यमवाप्नोति य एवं वेद इत्युपनिषत् सहना भवतु सहनो भुनक्तु सह वेद्यङ्करवावहै तेजस्विनावधेतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः गोविन्द ॐ मधुवातारताशते मधुक्षरन्धि सिन्धवः माध्वेर्णः संवदधेः लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देशं गामश्वं पुरुषानः अश्वपूर्वां रथमद्या
हस्तिनाथ प्रबोधिनीं श्रियं देवीमुपक्वरे श्रीर्मा देवी जुषतां कांसस्मितां हिरण्यप्राकार मार्द्राञ्ज्वलन्तीं दृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामि उपक्वरे श्रियं